अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदान्तदीपे प्रथमाध्यायस्य प्रथमपादस्य चतुर्थम् अधिकरणं समन्वयाधिकरणं तत्तु समन्वयात् इति एकसूत्रात्मकमेव इदमपि अधिकरणम्। अत्र पूर्वोक्तं शास्त्रप्रमाणकत्वमेव दृढयति। यद्यपि शास्त्रप्रमाणकत्वं यतो वा इमानि भूतानि जायन्ते इत्यादीनि वाक्यानि ब्रह्मप्रतिपादने प्रमाणं भवति इति उपपादितं। तद्धि शास्त्रप्रमाणकत्वं पुरुषार्थतया अन्वयाभावात् भवितुं नार्हति खलु इति आक्षिप्य पुरुषार्थतया अन्वयो भवितुमर्हत्येव इति स्फुटं प्रतिपाद्य तच्छास्त्रप्रमाणकत्वं साधयति। अतः अस्मिन्नपि अधिकरणे ब्रह्मणः शास्त्रप्रमाणकत्वं सम्भवति न वा इति विचार्यते इत्येव आदिमं वाक्यं प्रयुक्तम्। परमपुरुषं परं ब्रह्म तत्प्रतिपादने शास्त्रं प्रमाणम् इति तु शास्त्रं योनिः यस्य प्रमाणं, योनिः नाम प्रमाणं कारणं, तत् शास्त्रयोनि। शास्त्रयोनि किं ब्रह्म इत्यर्थः। तद्ब्रह्म शास्त्रयोनि शास्त्रप्रमाणकं। जगत्कारणे ब्रह्मणि शास्त्रं प्रमाणम्। अनुमानं वा उपमानं वा प्रत्यक्षं वा तद्विषये प्रमाणं न भवितुमर्हति। इदमेव प्रमाणम् इत्युक्तम्। सत्यं प्रत्यक्षादिकं भवितुं नार्हति परिमितविषयत्वात्। अतः शास्त्रं प्रमाणमित्युक्तं। परिमितविषयत्वात् अनुमानादीनां प्रमाणकत्वं मास्तु कामं, परन्तु शब्दः, श्रुतिः, वेदः, शास्त्रं तत्र प्रमाणं कथं भवितुमर्हति? इति इदानीम् अत्र विचार्यते। ब्रह्मणः शास्त्रप्रमाणकत्वं न भवितुमर्हति इति पूर्वः पक्षः। शास्त्रमेव प्रमाणं भवति, तद्विना अन्यत् किमपि न इति तु सिद्धान्तः। शास्त्रं प्रमाणं न भवितुमर्हति इत्येवं वदतां पूर्वपक्षिणाम् आशयः एक एव। पुरुषार्थतया अन्वय असम्भवात् इति तदेव उपपादयति। शास्त्रप्रमाणकत्वं ब्रह्मणः न सम्भवति इति पूर्वः पक्षः। कुतः? प्रवृत्तिनिवृत्त्यन्वयविरहेण ब्रह्मणः स्वरूपतः अपुरुषार्थत्वात्। ब्रह्म अपुरुषार्थं। पुरुषार्थम् इति चेत् पुरुषैः अर्थ्यमानं भवति। पुरुषैः अर्थ्यमानं भवति। अतः तत् अर्थयितुं, तत् सम्पादयितुं एते पुरुषाः, जीवाः वयं प्रवृत्ताः भवामः।
इदन्तु परं ब्रह्म तत् पुरुषैः अर्थ्यमानमेव नास्ति, नाम साध्यमानमेव नास्ति। सिद्धं ब्रह्म साध्यत्वमेव नास्ति एतस्मिन्। साध्यं चेत् प्रवृत्तिर्वा निवृत्तिर्वा भवेत्। यज्ञयागादिकम् अनुष्ठाय स्वर्गादिकं सम्पादयति, तत्र अनुष्ठानरूपप्रवृत्तिः अपेक्षिता भवति। तादृशप्रवृत्तिनिवृत्त्यादिकम् एतस्मिन् विषये नास्ति। अतः ब्रह्म पुरुषार्थमेव न अपुरुषार्थमिदम्। यथा धर्मः अर्थः कामो वा भवति, सः पुरुषैः अर्थ्यमानः भवति। तदर्थं पूर्णरूपेण प्रयासः भवति। तदर्थं कर्मसमुदयं करोति। तदर्थं विभिन्नानि कार्याणि सामग्रीसमुदयादिकं सर्वम् एकत्रीकरणं कृत्वा तदाधारेण एषः प्रवृत्तः अपि भवति। एकम् धर्मः अर्थः कामः तत्र तु एवं रूपेण भवति। अतः अग्निहोत्रादिषु प्रवृत्तिः भवति। प्रवृत्तिर्भूत्वा कर्मसमुदयम् अनुतिष्ठति, तदाधारेण फलं प्राप्नोति। अत्र तु ब्रह्मणि प्रवृत्तिनिवृत्त्यन्वयविरहिणः ब्रह्मणः स्वरूपेणैव अपुरुषार्थत्वात्। तत्र ब्रह्मविषये प्रवृत्त्यन्वयो वा निवृत्त्यन्वयो वा नास्त्येव। अतः तत् स्वरूपेणैव पुरुषार्थरूपं तत्त्वमेव न भवितुमर्हति। धर्मकामार्थादिकं तु कथमपि पुरुषैः अर्थ्यमानं भवति, सुखप्रापकं भवति। तदर्थं एषः प्रयत्नरतो भवति, तत् सम्पादयति, तेन सुखमश्नुते। एतत्तु स्वरूपतः एव पुरुषार्थं तत्त्वं, मोक्षरूपं तत्त्वं, ब्रह्मरूपं तत्त्वम्। अतः ब्रह्मणः पुरुषार्थत्वात् शास्त्रं एतस्मिन् प्रमाणं न भवति। पुरुषार्थबोधकत्वेन च शास्त्रस्य प्रामाण्यात्। शास्त्रम् इत्याकारकं पुरुषैः अर्थ्यमानत्वम् उपपादयति चेदेव तत् प्रमाणं भवति। अस्तु, तत्रापि अस्त्येव खलु। किमिति? उपासीता इति उपासनं वदति। उपासनं करोति चेत् ब्रह्म प्राप्नोति, मोक्षं प्राप्नोति इति। तत्र उपासनरूपस्य ध्यानस्य विधिः अस्त्येव खलु। यथा स्वर्गसाधनरूपेण अग्निहोत्रस्य साधनत्वं स्वर्गरूप फलसाधनत्वेन रूपेण अग्निहोत्रं विधीयते, तथा मोक्षरूप फलसाधनत्वेन रूपेण ध्यानम् उपासनं तस्य विधिः अस्त्येव खलु। इति चेत् ब्रह्म प्राप्त्यर्थ ब्रह्म ध्यानं तु तत्र उपपाद्यते, विधीयते। ध्यायीत इत्येवं रूपेणापि विधानं वर्तते। ध्यानं करोति, परन्तु ध्यानेन प्राप्यमाणं ब्रह्म इत्येवं रूपेण तु नास्ति। नाम कोऽर्थः? स्वर्गः नास्ति चेत् अग्निहोत्रस्य विधानं न सम्भवति। अतः स्वर्गः फलरूपेण भवेदेव। ब्रह्मरूप मोक्षरूप फल अभावेपि ध्यानस्य तु विधानं सम्भवति। ध्यानं विधीयते, ध्यानम् अनुतिष्ठति।
अनुष्ठाय तद् ब्रह्म प्राप्तव्यमेव इति तु न नियमः। तस्य प्राप्ति अभावेपि ध्यानं तु विहितं भवति। अतः स्पष्टयति ध्यान विधानस्य असत्यपि ब्रह्मणि संभवात्। असत्यपि ब्रह्मणि तत्र तु अग्निहोत्रं नास्ति, स्वर्गः नास्ति चेत् अग्निहोत्ररूपयागः एव सिद्धः न भवति। अत्र ध्यानं तु सम्भवति। ध्याने एकान्तरूपेण श्रुतौ उक्तरीत्या परमपुरुषस्य अन्यस्य कस्यापि वा सः अनुसन्धानं करोति। तेन अनुसन्धानेन तत् ब्रह्म प्राप्नोति इत्येवं रूपेण फलविधानं क्रियते। परन्तु ब्रह्मरूप फल अभावेपि ध्यानं तु सम्भवति। अतः वदति ध्यानविधिपरत्वेपि ध्यानविधित्वम् अस्ति इत्येवं रूपेण प्रदर्श्यते चेदपि ब्रह्मरूप फलाभावेपि ध्यानम् इत्याकारकं तु विहितं भवितुमर्हति। ध्यानं स्वतः एव परमपुरुषस्य अनुसन्धानं कारयति खलु। अतः तत्कृते मोक्षरूपफलस्य विधानं कर्तव्यमिति नास्ति। किं भवति? ब्रह्मवेद ब्रह्मैव भवति इति खलु उच्यते। ब्रह्मानुभवं प्राप्य किमश्नुते? ब्रह्मानुभवमेव प्राप्नोति, नाम ध्याने एव ब्रह्मानुभवं प्राप्नोति। अतः ध्याने प्राप्यमाण ब्रह्मानुभवात् मोक्षरूपस्य अपरस्य फलस्य प्राप्तिः इत्येवं रूपेण कथनस्य तत्र अपेक्षा न भवति। अतः स्पष्टयति ब्रह्मरूप फले असत्यपि ब्रह्मणि तद्ध्यान विधान संभवात् ध्यानस्य विधानं तु भवत्येव। अतः यत् किमर्थं न भवत्येव इत्युक्तम् इति चेत् तत्र प्रवृत्ति निवृत्ति अन्वय विरहः किमपि नास्ति। अनुसन्धानं करोति, अनुसन्धानमेव अश्नुते, प्राप्यमाणं किमपि नास्ति, एतदेव भवति। अतः ध्यानस्य विधानं तु असत्यपि ब्रह्मणि संभवति। मोक्षाभावेपि ध्यानस्य विधानं तु संभवति। अतः ब्रह्म सद्भावे तत् शास्त्रं प्रमाणम् इति सिद्धं न भवति। ब्रह्म चेत् ईश्वरः, ईश्वर अस्तित्वे ईश्वरस्य सद्भावे यत् शास्त्रं प्रमाणम् इति तात्पर्यं न भवति। अतः शास्त्रप्रमाणकत्वं ब्रह्मणः एतद् आधारेण उपपादयितुं न शक्यते अपुरुषार्थत्वात्। यदि स्वरूपतः पुरुषार्थरूपः भवति तदानीम् एतत् करोतु एतदश्नुते। एतादृश यागसमुदयस्य अनुष्ठाने सति अन्ततो गत्वा तत्तादृशं स्वर्गरूपं फलं प्राप्नोति। प्रवृत्तिर्वा निवृत्तिर्वा तत्र सम्भवति। अत्र तु ध्यानम् इत्याकारकम् एकं कार्यं वर्तते इत्यस्ति चेदपि तद्ध्यानेनापि प्राप्यमाणं परं ब्रह्म इत्येवं रूपेण सिद्धं न भवति। अतः ब्रह्म सद्भावे इदं ध्यानं न हि प्रमाणं भवितुमर्हति। ध्यानस्य विधानं वर्तते चेदपि। अतः ब्रह्म सद्भावे इदं शास्त्रं प्रमाणम् इति
तात्पर्यं न भवति यतः ब्रह्मणः शास्त्रप्रमाणकत्वं न सम्भवति इत्येवं रूपेण प्रबले पूर्वपक्षे प्राप्ते उच्यते राद्धान्तस्तु ब्रह्म प्रतिपादनं करोति खलु तद् ब्रह्म प्रतिपादनमेव स्वतः एव तत् पुरुषार्थरूपम् पुरुषैः प्रवृत्त्या निवृत्त्या वा प्राप्यमाणं किमपि भवति चेदेव पुरुषार्थः इति न पुरुषार्थः इत्याकारकः प्रवृत्तिनिवृत्त्याद्यन्वय विरही अपि भवति कथम् इति चेत् एकस्य वस्तुनः विषयस्य ज्ञानमेव स्वतः पुरुषार्थो भवति तेन ज्ञानेन प्राप्यं किमपि भवितव्यम् इति तु न नियमः कथम् इति चेत् एकम् उदाहरणं ददाति गृहे पितरः भवन्ति पितामहाः भवन्ति प्रपितामहाः भवन्ति एतेषां गुणातिशयप्रतिपादनं कुर्वन्ति तेषां स्वरूप उपवर्णनं कुर्वन्ति ते एवमासन् तादृशाः तेषां गुणः एतादृशः एते एवं एवं कुर्वन्तः आसन् इत्यादि रूपेण तेषां महिमा प्रतिपादनं क्रियते तद् ज्ञानं तद्विषयक जीवन वृत्तान्तारिकमेव स्वरूपतः पुरुषार्थरूपम् तज्ज्ञानेन किमपि प्राप्यमानं न भवति तज्ज्ञानेन एषः पूर्णरूपेण प्रेरितः भवति सत्यं खलु अतः केचन विषयाः स्वतः तद् केचन किञ्चित् ज्ञानमित्याकारकम् अतिशायितं ज्ञानमित्याकारकं स्वतः एव पुरुषार्थरूपं भवति तेन किमपि प्राप्यमानं भवितव्यम् इति तु न नियमः एवं परमपुरुषस्य स्वरूपोपवर्णनं भवति खलु निरतिशयस्वरूपोपवर्णनम् अनन्तकल्याणगुणात्मकः अयम् आनन्दस्वरूपः अयम् इत्यादि तदीयस्वरूपोपपादनमेव स्वतः एव पुरुषार्थरूपम् मंदिरं गच्छति दर्शनं करोति किं प्राप्नोति तत्र इति चेत् किमपि न तद्दर्शनेन किमपि प्राप्यते वा इति चेत् न दर्शनेन दर्शनमेव क्रियते दर्शनेन कृते तदेव स्वतः पुरुषार्थरूपम् किमर्थमिति चेत् निरतिशयगुणातिशययुक्तं तत् परं ब्रह्म परं तत्त्वं तदीय दिव्यमङ्गलविग्रहः आभूषणैः विविधैः पूर्णरूपेण वैभवपूर्णरूपेण अलङ्कृतः तद्दर्शनं प्राप्नोति तद्दर्शनेन निरतिशय आनन्दमश्नुते किमपि अपरं तेन प्राप्यमाणमिति न तद्दर्शनस्य दर्शनमेव फलं नाम तदेव स्वतः पुरुषार्थरूपम् यत् जीवन ज्ञानं भवति अन्यस्य कस्यापि तदपि स्वतः पुरुषार्थरूपं तेन प्राप्यमानं किमपि न तेन किञ्चिदिव एषः प्रेरितः भवति तत् प्रेरणा इत्याकारकं प्राप्नोति खलु तत् प्रेरणया एषोऽपि स्वतः तत्तादृश कल्याणगुणैः मन्दं मन्दम् आवृतः भवति
अतः परं ब्रह्म तत्त्वं यद्वर्तते तत् स्वतः एव पुरुषार्थरूपं कुतः अनवधिकातिशय आनन्दस्वरूपं परं ब्रह्म यतोहि तत् अनवधि अतिशायित आनन्दः तस्य आनन्दस्य अवधिः अपि नास्ति इयत्ता परिमितिः अपि नास्ति अतः न अवधिः यस्य आनन्दस्य तदानन्दम् अनवधिकातिशय आनन्दम् तादृशस्य परं ब्रह्मतत्त्वस्य ज्ञानं यद्वर्तते तदेव निरतिशयपुरुषार्थरूपम् तस्य पुरुषार्थस्य अतिशयः एतावान् इति वक्तुमेव न शक्यते तावान् पुरुषार्थरूपः सः अतः निर्गतः अतिशयः यस्मात् सः निरतिशयः तादृशः पुरुषार्थरूपः सः अन्यैः कैश्चिद्भिरपि प्रवृत्तिनिवृत्त्यादिभिः अपि प्राप्यमाणं यद्वर्तते तत्सर्वमपि सातिशयम् इदं तु निरतिशयम् इत्यर्थः अतः निरतिशयपुरुषार्थरूपमिदम् अतः निरतिशयपुरुषार्थत्वात् तस्य परं ब्रह्मणः शास्त्रगम्यत्वं शास्त्रप्रमाणकत्वं सम्भवत्येव तत् कुत्र प्रतिपाद्यते श्रुतावेव उच्यते किमिति उच्यते ब्रह्म आनन्दो ब्रह्म इत्येव वदति आनन्दो ब्रह्मेति व्यजानात् आनन्दो ब्रह्म यदेष आकाश आनन्दो न स्यात् यतो वा इमानि भूतानि जायन्ते येन जाता यतो वाचो निवर्तन्ते यतो वा इमानि भूतानि तु कारणत्वं वदति यतो वाचो आनन्दस्य अवधिः निरतिशयमिति वक्तव्यं खलु वागपि तादृश आनन्दस्य उपपादने समर्थं न भवति वागेव किं मनः अपि न भवति अतः वाङ्मनोगोचरं ब्रह्म इत्येवं रूपेण उच्यते अतः मनसा अप्राप्य मनसा सह इति स्पष्टं वाक्यं तत्रैव आनन्दो आनन्दं ब्रह्मणो विद्वान् न बिभेति ब्रह्मणः आनन्दस्वरूपं यः अवजानाति साक्षात्करोति अवगच्छति तदीयं निरतिशय आनन्दस्वरूपं यः अवजानाति सः कदाचन न बिभेति कुतश्चन न बिभेति यस्मात् कस्माच्चिदपि तत्कृते भीतिरेव न भवति यस्मात् कस्माच्चिदिति किं यदा कदापि यस्मिन् कस्मिन्नपि काले तत्कृते भीतिर्न भवति रात्रिर्वा भवेत् दिवा वा भवेत् पूर्ण अमावास्या वा भवेत् अरण्यादिस्थानं वा भवेत् यत्र क्वापि निबिड अरण्यादिष्वपि तत्कृते भीतिर्न भवति यतोहि सः निरतिशय आनन्दस्वरूपस्य परं ब्रह्मतत्त्वस्य ज्ञानी तत्स्वरूपावगतिरभूत् अतः तत्परं ब्रह्म यद्वर्तते स्वरूपतः एव अपुरुषार्थरूपं न स्वरूपतः एव पुरुषार्थरूपं तत् किमपि प्रयत्नादिना प्रवृत्तिनिवृत्त्यादिना अधिगम्यते चेदेव तत् अर्थ्यमानं भवति इति तु न एतद् ज्ञानमेव पुरुषार्थरूपम् अतः इदं ब्रह्म इत्यादिभिः अनवधिकातिशयं स्वरूपं ब्रह्म इति प्रतिपाद्यते अतः ब्रह्म स्वेन परेण वाप्यनुभूयमानं
ब्रह्म यः अनुभवति सः स्वतः एव पुरुषार्थस्वरूपस्य तस्य परब्रह्म तत्त्वस्य आनन्दम् अश्नुते। निरतिशय आनन्दस्वरूपमेव तत् अनुभूयमानं तत्प्रतिपादनपरस्यैव साक्षात् पुरुषार्थान्वयः। अतः तत्प्रतिपादनपरं यत्किमपि वाक्यं वर्तते तत् तस्य साक्षात् पुरुषार्थे एव अन्वयः। तस्मात् अन्यत् किमपि प्राप्यमानम् इत्येवं रूपेण न भवति। अतः तज्ज्ञानमेव पुरुषार्थरूपं। प्रवृत्तिनिवृत्तिपरस्य तु यद् प्रवृत्तिनिवृत्तिपरं वाक्यं किमपि भवति चेत् तद्वाक्यं फलसम्बन्धं प्राप्य अनन्तरम् एतत् पुरुषार्थरूपं भवति। एतस्य कृते फलसम्बन्धस्य आवश्यकता एव नास्ति, स्वतः एव तत् फलस्वरूपं। यद् अग्निहोत्रज्ञानं प्राप्य तत्कर्म अनुतिष्ठति चेत् अनन्तरं तत्कृते तत्तादृशं स्वर्गादिरूपं फलं प्राप्तं भवति। एतस्य कृते एवं नास्ति, तत्साध्यफलसम्बन्धादिति न, साक्षादेव पुरुषार्थरूपम्। अतः स्पष्टयन्ति तत्प्रतिपादनपरस्यैव साक्षात् पुरुषार्थान्वयः। तत्प्रतिपादनपरं यत् वाक्यं वर्तते, वेदान्तवाक्यं वर्तते, तत्सर्वमपि तस्य सर्वस्यापि साक्षादेव पुरुषार्थान्वयः। प्रवृत्तिनिवृत्तिपरस्य तु तत्साध्यफलसम्बन्धात् पुरुषार्थान्वयः। प्रवृत्तिनिवृत्तिपरं वाक्यं भवति चेत् तत्प्रवर्तते निवर्तते इति भवति, तदाधारेण प्रवृत्तो भवति निवृत्तो भवति। तदानीं तत्प्रवृत्तो भूत्वा यत् प्राप्नोति फलं तत्फलसम्बन्धेनैव तस्य पुरुषार्थान्वयः, तद्वाक्यस्य पुरुषार्थान्वयः। यदि फलसम्बन्धो न भवति तर्हि तद्वाक्यस्य पुरुषार्थान्वयो न भवति। इत्येवं रूपेण तत्र निर्वाहः कार्यः भवति। अत्र तु एवं नास्ति, साक्षादेव पुरुषार्थान्वयः। अतः पुरुषार्थान्वयसम्भवात् ब्रह्मप्रतिपादकानि वाक्यानि प्रमाणरूपाण्येव भवन्ति। अतः स्पष्टयन्ति समन्वयात् पुरुषार्थे सम्यगन्वयात्। नाम कोऽर्थः? कर्मप्रतिपादकानि वाक्यानि यानि प्रवृत्तिनिवृत्तिपराणि वर्तन्ते तानि पुरुषार्थे सम्यगन्वयं न प्राप्नुवन्ति, तत्साध्यफलसम्बन्धेन अन्वयं प्राप्नुवन्ति। अस्य तु एवं नास्ति, साक्षात् पुरुषार्थान्वयः। अतः सम्यगन्वयात् समन्वयात् तत् सम्भवति, शास्त्रप्रमाणकत्वं सम्भवति। यत् शास्त्रयोनित्वादित्येवं रूपेण पूर्वतनसूत्रे शास्त्रप्रमाणकत्वं प्रतिपादितं, तच्छास्त्रप्रमाणकत्वं ब्रह्मणि पुरुषार्थान्वयस्य सम्यक् विद्यमानत्वात् सम्यक् भूयमानत्वात् सम्भवति। ये परं पुरुषार्थान्वय असम्भवात् न सम्भवति इति वदन्ति, तत् निराकरोति तु इति शब्देन। तत्तु समन्वयात्, तु इत्यनेन शङ्कायाः व्यावृत्तिः। यद् प्रसक्तशङ्का क्या अपुरुषार्थस्य अन्वय पुरुषार्थ अन्वय असम्भवात् न भवति इति। न पुरुषार्थान्वयः भवत्येव। पुरुषार्थान्वयः न भवति इति वदतां तेषां का युक्तिः इति चेत् प्रवृत्तिनिवृत्त्यन्वयविरहः इति। अत्र प्रवृत्तिनिवृत्त्यन्वयविरहस्य अपेक्षा एव नास्ति, साक्षादेव ब्रह्मस्वरूपज्ञानं पुरुषार्थरूपमेव। अतः साक्षात् पुरुषार्थान्वयः अत्रैव वर्तते, सम्यगन्वयः अत्रैव वर्तते। तत्र तु फलसम्बन्धेनैव अन्वयः वक्तव्यः।
अतः सम्यगन्वयात् समन्वयात् पूर्वसूत्रोदितं शास्त्रयोनित्वं सिद्ध्यति. कथं सिद्ध्यति? समन्वयात् सिद्ध्यति. समन्वयात् सम्यक् अन्वयः समन्वयः. सम्यक् कुत्र अन्वयः? कथमन्वयः? पुरुषार्थतया अन्वयः. सम्यक् साक्षात् पुरुषार्थतया एव अन्वयः. कथं? वेदितुः कथम् अन्वयो भवति? यः ब्रह्म वेत्ति तत्कृते निरतिशय आनन्दस्वरूपत्वेन, वेदितुः निरतिशय आनन्दस्वरूपत्वेन परमपुरुषार्थरूपे परे ब्रह्मणि वेदकतया शास्त्रस्य अन्वयात्. वेत्ता एषः कं वेत्ति? परं ब्रह्म वेत्ति. कथं वेत्ति? आनन्दस्वरूपरूपेण वेत्ति. आनन्दस्वरूपरूपेण वेत्ति, अतः एषोऽपि आनन्दस्वरूपः भवति. अतः साक्षात् पुरुषार्थतया पुरुषार्थरूपे परे ब्रह्मणि अन्वयः अभूत्. कस्य? वेद्यस्य एतस्य परं ब्रह्मतत्त्वस्य. अतः वेदकं किं भवति? शास्त्रं भवति. अतः ब्रह्मणि वेदकत्वेन रूपेण शास्त्रम् अन्वितं भवति. शास्त्रस्यास्य वेदकत्वेन रूपेण अन्वयात् ब्रह्मणः शास्त्रप्रमाणकत्वं सम्भवति. शास्त्रप्रमाणकत्वं सिद्ध्यत्येव. वयं न इति वदामः चेदपि शास्त्रप्रमाणकत्वं परब्रह्मतत्त्वस्य कृते एव सम्यक् अन्वयो भवति. अन्येषां तु शास्त्रप्रमाणकत्वं मिथ्याकारकत्वं तु तत् फलसम्बन्धेन योजनीयं भवति. एतस्य कृते तु स्वतः तदेव फलम्. अतः फलसम्बन्धेन एतस्य कृते शास्त्रस्य प्रमाणकत्वान्वयः इति नास्ति. अतः सम्यगन्वयात् इत्येवं रूपेण स्पष्टम् उपपादितम् इति. इदं तत्तु समन्वयात् इति एकसूत्रात्मकं समन्वयाधिकरणं सम्पूर्णम्. अस्तु, अग्रे ईक्षत्यधिकरणं, तदग्रिमे वर्गे आलोकयामः. महाभिषेकस्य सत्त्वात् भवतापि तत्र निर्गन्तव्यम्.